ॐ अधी अन्नपूर्णास्तोत्रं नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी निर्धूताखिलघोरपावनकरी प्रात्यक्षमाहेश्वरी प्रारेयाचलवञ्च पावनकरी काशीपुराधीश्वरी दीक्ष्यां देहि कृपावलम्बनकरी माता नपुण्येश्वरी नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी मुक्ताहारविलम्बमानविलसाद्वक्षोजकुम्भान्तरी काश्मीरागुर्वासिताङ्गरुचिरे काशीपुराधीश्वरी भीक्ष्यां देहि कृपावलम्बनकरी माता न पुण्येश्वरी योगानन्दकरी रिपुच्छयकरी धर्मार्थनिष्ठाकरी चन्द्रार्कानलभासमानलहरी त्रैलोक्यरक्षा करी, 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 करी। काशीपुराधीश्वरी दीक्षां देहि कृपावलम्बनकरी मातान्नपुण्येश्वरी कैलासाचलकन्दरालय करी कैला गौरी उमाशङ्करी कौमारि निगमार्थगोचरकरी ओङ्कार विजाचरी मोक्षद्वारकपाठपाटनकरी भिक्षां देहि कृपावलम्बनकरी माता दृश्या दृश्यादृश्यविभूतिवाहनकरी ब्राह्मण्डभाण्डोदरी लीलानाटकसूत्रभेदनकरी विज्ञानदीपाङ्कुरी श्रीविश्वे काचीपुराधीश्वरी भीक्षां देहि कृपावलम्बनकरी मातान्नपुण्येश्वरी उर्वी सर्वजनीश्वरी भगवती मातान्नपुण्येश्वरी वीणी नीलसमानकुन्तलहरी नित्यान्नदानेश्वरी सर्वानन्दकरी सदाशुभकरी काशीपुराधीश्वरी भीक्ष्या देहि कृपावलम्बनकरी माता नपुण्येश्वरी आदि शान्तसमस्तवर्णनकरी शम्भोस्त्रि भावाकरी काश्मीरात्रिजलेश्वरी त्रिलहरी नित्याङ्कुरासर्वरी कामाकाङ्क्षकरी जनोदयकरी काचिपुराधीश्वरी वीक्ष्यां देहि कृपावलम्बनकरी माता नपुण्येश्वरी देवी सर्वविचित्ररत्नरचिता दाचायणी सुन्दरी वामं स्वादुपयोधरप्रियकरी सौभाग्यमाहेश्वरी भक्ताभीष्टकरी सदा सुभकरी काचीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी माता पुण्येश्वरी चन्द्रारकानलकोटिकोटिसदृशा चन्द्रासु बिम्बाधरी चन्द्रार्काग्निशमानकुन्तलधरी चन्द्रार्कवर्णेश्वरी माला पुस्तकपाशशाङ्कुशधरी का काशीपुराधीश्वरी दीक्षान् देहि कृपावलम्बनकरी माता न पुण्येश्वरी क्षत्रत्राणकरि माता कृपासागरी साक्षान् सदाशिवकरी विश्वेश्वरा श्रीधरी दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी भीक्ष्यां देहि कृपावलम्बनकरी मातान्नपुण्येश्वरी अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भीक्ष्यां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरः बान्धवः शिवभक्ताश्च स्वदेशो भुवनात्रयम् बान्धवाः शिवभक्ताश्च स्वदेशो भुवनत्रयं नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नकरी निर्दूताखिलघोरपावनकरी प्रात्यक्ष माहेश्वरी प्रारेयाचलवंशपावनकरी काशीपुराधीश्वरी दीक्षां देहि कृपावलम्बनकरी माता नपुण्येश्वरी नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी मुक्ताहारविलम्बमानविलसाद्वक्षोजकुम्भान्तरी काश्मीरागुर्वासिताङ्गरुचिरे काशीपुराधीश्वरी भीक्ष्यां देहि कृपावलम्बनकरी माता न पुण्येश्वरी योगानन्दकरी रिपुच्छयकरी धर्मार्थनिष्ठाकरी चन्द्रार्कानलभासमानलहरी त्रैलोक्यरक्षा करी सर्वैश्वर्य समस्त काशीपुराधीश्वरी भीक्षां देहि कृपावलम्बनकरी माता नपुण्येश्वरी कैलासाचलकन्दरालय करी कैला गौरी उमाशङ्करी कौमारी निगमार्थगोचरकरी ओङ्कार बीजाचरी मोक्षद्वारकपाठपाठनकरी भिक्षां देहि कृपावलम्बनकरी माता नपुण्येश्वरी दृश्यादृश्यविभूतिवाहनकरी ब्राह्मण्डभाण्डोदरी लीलानाटकसूत्रभेदनकरी विज्ञानदीपाङ्कुरी श्रीविश्वे प्रसादनकरी काचीपुराधीश्वरी भीक्षां देहि कृपावलम्बनकरी मातान्नपुण्येश्वरी उर्वी सर्वजनीश्वरी भगवती मातान्नपुणेश्वरी वीणी नीलसमानकुन्तलहरी नित्यान्नदाेश्वरी सर्वानन्दकरी शुभकरी काशीपुराधीश्वरी भीक्ष्या देहि कृपावलम्बनकरी माता नपुण्येश्वरी आधीक्षान्तसमस्तवर्णनकरी शम्भोत्रि भावाकरी काश्मीरात्रिजलेश्वरी त्रिलहरी नित्याङ्कुरासर्वरी कामाकाङ्क्षकरी जनोदयकरी काचिपुराधीश्वरी वीक्ष्यां देहि कृपावलम्बनकरी माता नपुण्येश्वरी देवी सर्वविचित्ररत्नरचिता दाचायणी सुन्दरी वामं सौभाग्य माहेश्वरी। भक्ताभीष्टकरी सदा सुवकरी काचीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी माता नपुण्येश्वरी चन्द्रारकानलकोटिकोटिसदृशा चन्द्रासु बिम्बाधरी चन्द्रार्काग्निशमानकुन्तलधरी चन्द्रार्कवर्णेश्वरी माला पुस्तकपाशशाङ्कुशधरी का काशीपुराधीश्वरी भीक्षान् देहि कृपावलम्बनकरी माता नपुण्येश्वरी क्षत्रत्राणकरि महाभवकरी माता कृपासागरी साक्षान् मोक्षकरि विश्वेश्वरा श्रीधरी दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी भीक्ष्यां देहि कृपावलम्बनकरी मातान्नपुण्येश्वरी अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भीक्ष्यां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरः बान्धवाः शिवभक्ताश्च स्वदेशो भुवनत्रयं बान्धवाः शिवभक्ताश्च स्वदेशो भुवनत्रयं नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी निर्धूताखिलघोरपावनकरी प्रात्यक्षमाहेश्वरी प्रारेयाचलवञ्च पावनकरी काशीपुराधीश्वरी दीक्षां देहि कृपावलम्बनकरी माता नपुण्येश्वरी नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी मुक्ताहारविलम्बमानविलसाद्वक्षोजकुम्भान्तरी काश्मीरागुर्वासिताङ्गरुचिरे काशीपुराधीश्वरी भीक्ष्यां देहि कृपावलम्बनकरी माता न पुण्येश्वरी योगानन्दकरी रिपुच्छयकरी धर्मार्थनिष्ठाकरी चन्द्रार्कानलभासमानलहरी त्रैलोक्यरक्षा करी, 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 करी। काशीपुराधीश्वरी ीक्षां देहि कृपावलम्बनकरी मातान्नपुण्येश्वरी कैलासाचलकन्दरालय कैलासाचलकन्दरालयकरी गौरी उमाशङ्करी कौमारी निगमार्थगोचरकरी ओङ्कारवीजाचरी मोक्षद्वारकपाडपाटनकरी काशीपुराधीश्वरी भिक्षां देहि मनकरी माता नपुण्येश्वरी दृश्यादृश्यविभूतिवाहनकरी ब्राह्मण्डभाण्डोदरी लीलानाटकसूत्रभेदनकरी विज्ञानदीपाङ्कुरी श्रीविश्वे प्रसादनकरी काञ्चीपुराधीश्वरी भीक्षां देहि कृपावलम्बनकरी मातान्नपुण्येश्वरी उर्वी सर्वजनीश्वरी भगवती मातान्नपुण्येश्वरी वीणी नीलसमानकुन्तलहरी नित्यान्नदानेश्वरी सर्वानन्दकरी सदाशुभकरी काशीपुराधीश्वरी वीक्ष्यां देहि कृपावलम्बन करी माता नपुण्येश्वरी आदीक्षान्तसमस्तवर्णनकरी शम्भोत्रि भावाकरी काश्मीरात्रिजलेश्वरी त्रिलहरी नित्याङ्कुरासर्वरी कामाकाङ्क्षकरी जनोदयकरी काचिपुराधीश्वरी वीक्ष्यां देहि कृपावलम्बन करी माता न पुण्येश्वरी देवी सर्वविचित्ररत्नरचिता दाचायणी सुन्दरी वामं स्वादुपयोधर प्रियकरी सौभाग्यमाहेश्वरी भक्ताभीष्टकरी सदा सुभकरी काचीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी माता नपुण्येश्वरी चन्द्रारकानलकोटिकोटिसदृशा चन्द्रासु बिम्बाधरी चन्द्रार्काग्निशमानकुन्तलधरी चन्द्रार्कवर्णेश्वरी माला पुस्तकपाशसाङ्कुशधरी का काशीपुराधीश्वरी भीक्षान् देहि कृपावलम्बन करी माता नपुण्येश्वरी क्षत्रत्राणकरि महाभवकरि माता कृपासागरी साक्षान्मोक्षकरि सदाशिवकरी विश्वेश्वरा श्रीधरी क्रन्दकरी निरामयकरी काशीपुराधीश्वरी भीक्ष्यां देहि कृपावलम्बनकरी मातान्नपुण्येश्वरी अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भीक्ष्यां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरः बान्धवा शिवभक्ताश्च स्वदेशो भुवनत्रयं बान्धवाः शिवभक्ताश्च स्वदेशो भुवनत्रयं नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी निर्धूताखिलघोरपावनकरी प्रात्यक्षमाहेश्वरी प्रारेयाचलवंशपावनकरी काचीपुराधीश्वरी भीक्ष्यां देहि कृपावलम्बनकरी माता नपुण्येश्वरी नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी मुक्ताहारविलम्बमानविलसाद्वक्षोजकुम्भान्तरी काश्मीरागुर्वासिताङ्गरुचिरे काशीपुराधीश्वरी भीक्ष्यां देहि कृपावलम्बनकरी माता न पुण्येश्वरी योगानन्दकरी रिपुच्छयकरी धर्मार्थनिष्ठाकरी चन्द्रार्कानलभासमानलहरी त्रैलोक्यरक्षा करी, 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 करी। काशीपुराधीश्वरी भीक्षां देहि कृपावलम्बनकरी मातान्नपुण्येश्वरी कैलासाचलकन्दरालय कैलासाचलकन्दरालयकरी गौरी उमाशङ्करी कौमारी निगमार्थगोचरकरी ओङ्कार बीजाचरी मोक्षद्वारकपाठपाठनकरी भिक्षां देहि कृपावलम्बनकरी माता नपुण्येश्वरी द्रिश्य भांडोदरी। ब्राह्मण्डभाण्डोदरी लीलानाटकसूत्रभेदनकरी विज्ञानदीपाङ्कुरी श्रीविश्वे शमनः प्रसादनकरी काञ्चीपुराधीश्वरी भीक्षां देहि कृपावलम्बनकरी मातान्नपुण्येश्वरी उर्वी सर्वजनीश्वरी भगवती मातान्नपुण्येश्वरी वीणी नीलसमानकुन्तलहरी नित्यान्नदानेश्वरी सर्वानन्दकरी सदाशुभकरी काशीपुराधीश्वरी वीक्ष्यां देहि कृपावलम्बनकरी माता नपुण्येश्वरी आदीक्षान्तसमस्तवर्णनकरी शम्भोस्त्रि भावाकरी काश्मीरात्रिजलेश्वरी त्रिलहरी सर्वरी कामाकाङ्क्षकरी जनोदयकरी काथीपुराधीश्वरी वीक्ष्यां देहि कृपावलम्बनकरी करी माता नपुण्येश्वरी देवी सर्वविचित्ररत्नरचिता दाचायणी सुन्दरी वामं स्वादुपयोधरप्रियकरी सौभाग्यमाहेश्वरी भक्ताभीष्टकरी सदा सुभकरी काचीपुराधीश्वरी पुराधीश्वरी देहि कृपावलम्बनकरी माता नपुण्येश्वरी चन्द्रारकानलकोटिकोटिसदृशा चन्द्रासु बिम्बाधरी चन्द्रार्काग्निशमानकुन्तलधरी चन्द्रार्कवरणेश्वरी माला पुस्तकपाशसाङ्कुशधरी का काशीपुराधीश्वरी भीक्षान्देहि कृपावलम्बनकरी माता न पुण्येश्वरी क्षत्रत्राणकरि महाभवकरि माता कृपासागरी साक्ष्यान् मोक्षकरि सदाशिवकरी विश्वेश्वरा श्रीधरी दक्षा क्रन्दकरी निरामयकरी काशीपुराधीश्वरी भीक्ष्यां देहि वनकरी माता नपुण्येश्वरी अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भीक्ष्यां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरः बान्धवा शिवभक्ताश्च स्वदेशो भुवनात्रयम् बान्धवः शिवभक्ताश्च स्वदेशो भुवनात्रयम् नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी निर्धूताखिलघोरपावनकरी प्रात्यक्षमाहेश्वरी प्रारेयाचलवञ्च पावनकरी दीक्ष्यां देहि कृपावलम्बनकरी माता नपुण्येश्वरी नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी मुक्ताहारविलम्बमानविलसाद्वक्षोजकुम्भान्तरी काश्मीरागुर्वासिताङ्गरुचिरे काशीपुराधीश्वरी भीक्ष्यां देहि कृपावलम्बनकरी माता न पुण्येश्वरी योगानन्दकरी रिपुच्छयकरी धर्मार्थनिष्ठाकरी चन्द्रार्कानलभासमानलहरी त्रैलोक्यरक्षा करी, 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 करी। काशीपुराधीश्वरी भीक्षां देहि कृपावलम्बनकरी माता नपुण्येश्वरी कैलासाचलकन्दरालयकरी गौरी उमाशङ्करी कौमारि निगमार्थगोचरकरी ओङ्कारबीजाचरी मोक्षद्वारकपाठपाठनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी माता नपुण्येश्वरी दृश्यादृश्यविभूतिवाहनकरी ब्राह्मण्डभाण्डोदरी लीलानाटकसूत्रभेदनकरी विज्ञानदीपाङ्कुरी श्रीविश्वे प्रसादनकरी काचीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपुण्येश्वरी उर्वी सर्वजनीश्वरी भगवती मातान्नपुण्येश्वरी वीणी नीलसमानकुन्तलहरी नित्यान्नदानेश्वरी सर्वानन्दकरी सदाशुभकरी काशीपुराधीश्वरी वीक्ष्या देहि कृपावलम्बनकरी माता आदि समस्त नपुण्येश्वरी आधीक्षान्तसमस्तवर्णनकरी शम्भोत्रि भावाकरि काश्मीरात्रिजलेश्वरी त्रिलहरी सर्वरी नित्याङ्कुरासर्वरी कामाकाङ्क्षकरी जनोदयकरी काचिपुराधीश्वरी वीक्ष्यां देहि कृपावलम्बन करी माता नपुण्येश्वरी देवी सर्वविचित्ररत्नरचिता दाचायणी सुन्दरी वामं स्वादुपयोधरप्रियकरी सौभाग्यमाहेश्वरी भक्ताभीष्टकरी सदा सुवकरी पुराधीश्वरी भीक्षां देहि कृपावलम्बनकरी माता नपुण्येश्वरी चन्द्रारकानलकोटिकोटिसदृशा चन्द्रासु बिम्बाधरी चन्द्रार्काग्निशमानकुन्तलधरी चन्द्रार्कवरणेश्वरी माला पुस्तकपाशशाङ्कुशधरी का काशीपुराधीश्वरी भीक्षान्देहि कृपावलम्बनकरी माता नपुण्येश्वरी क्षत्रत्राणकरी महाभवकरि माता कृपासागरी साक्षान् सदाशिवकरी विश्वेश्वरा श्रीधरी दक्षाक्रन्दकरी निरामय करी काचीपुराधीश्वरी भीक्ष्यां देहि कृपावलम्बनकरी मातान्नपुण्येश्वरी अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भीक्ष्यां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरः बान्धवा शिवभक्ताश्च स्वदेशो भुवनात्रयम् बान्धवाः शिवभक्ताश्च स्वदेशो भुवनत्रयं नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नकरी निर्धूताखिलघोरपावनकरी प्रत्यक्षमाहेश्वरी प्रारेयाचलवञ्च पावनकरी काशीपुराधीश्वरी दीक्षां देहि कृपावलम्बनकरी माता नपुण्येश्वरी नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी मुक्ताहारविलम्बमानविलसाद्वक्षोजकुम्भान्तरी काश्मीरागुरुवासिताङ्गरुचिरे काशीपुराधीश्वरी भीक्ष्यां देहि कृपावलम्बनकरी माता न पूर्णेश्वरी योगानन्दकरी रिपुच्छयकरी धर्मार्थनिष्ठाकरी चन्द्रार्कानलभासमानलहरी त्रैलोक्यरक्षा सर्वैश्वर्य काशीपुराधीश्वरी भीक्षां देहि कृपावलम्बनकरी माता नपुण्येश्वरी कैलासाचलकन्दरालय करी कैला गौरी उमाशङ्करी कौमारि निगमार्थगोचरकरी ओङ्कार बीजाचरी मोक्षद्वारकपाठपाठनकरी भिक्षां देहि कृपावलम्बनकरी माता नपुण्येश्वरी दृश्यादृश्यविभूतिवाहनकरी ब्राह्मण्डभाण्डोदरी लीलानाटकसूत्रभेदनकरी विज्ञानदीपाङ्कुरी श्रीविश्वे प्रसादनकरी काचीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी पुन्नेश्वरी। उर्वी सर्वजनीश्वरी भगवती मातान्नपुणेश्वरी वीणी नीलसमानकुन्तलहरी नित्यान्नदानेश्वरी सर्वानन्दकरी सदाशुभकरी काशीपुराधीश्वरी भीक्ष्या देहि कृपावलम्बनकरी माता नपुण्येश्वरी आदि शान्तसमस्तवर्णनकरी शम्भोत्रि भावाकरी काश्मीरात्रिजलेश्वरी त्रिलहरी नित्याङ्कुरासर्वरी कामाकाङ्क्षकरी जनोदयकरी काचिपुराधीश्वरी वीक्ष्यां देहि कृपावलम्बन करी माता नपुण्येश्वरी देवी सर्वविचित्ररत्नरचिता दाचायणी सुन्दरी वामं स्वादुपयोधरप्रियकरी सौभाग्यमाहेश्वरी भक्ताभीष्टकरी सदा काची काचीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी माता नपुण्येश्वरी चन्द्रारकानलकोटिकोटिसदृशा चन्द्रासु बिम्बाधरी चन्द्रार्काग्निशमानकुन्तलधरी चन्द्रार्कवर्णेश्वरी माला पुस्तकपाशसाङ्कुशधरी का काशीपुराधीश्वरी भीक्षां देहि कृपावलम्बनकरी माता नपुण्येश्वरी क्षत्रत्राणकरि महाभवकरि माता कृपासागरी साक्षान्मोक्षकरि सदाशिवकरि विश्वेश्वरा श्रीधरी क्रन्दकरी निरामयकरी काशीपुराधीश्वरी भीक्ष्यां देहि वनकरी माता नपुण्येश्वरी अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भीक्ष्यां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरः धवाः शिवभक्ताश्च स्वदेशो भुवनात्रयम् बान्धवाः शिवभक्ताश्च स्वदेशो भुवनात्रयम् ओ इति श्रीमत्परमहंस परिभ्राजकाचार्यस्य श्री शिष्यस्य श्रीमच्छङ्करभागवतः कृतौ अन्नपूर्णास्तोत्रम् सम्पूर्णम्